ओम नमो हिरण्यगर्भकपिलपतञ्जलिभ्यः सांख्ययोगसम्प्रदायकर्तृभ्यः परमर्षिभ्यो महद्भ्यो गुरुभ्यः श्रीगुरुभ्यो नमः। अहं जनार्दनसुवेदी नाम केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीरघुनाथकीर्तिपरिसरस्य दर्शनविभागस्य सहायकाचार्यः। सांख्यदर्शनानुसारं सामान्यतया सत्कार्यवादं निरूपयितुम् उपक्रमे सांख्यशास्त्रस्य आरम्भः किमर्थं कर्तव्यम् इति आदौ प्रतिपाद्य सांख्यकारिकायाम् ईश्वरकृष्णेन त्रिविधानि प्रमाणानि प्रतिपादितानि। सांख्यशास्त्रे प्रतिपादितानां पञ्चविंशतितत्त्वानां त्रिभिः प्रमाणैः सिद्धिः कर्तव्या इति धिया। तत्र केषाञ्चित् पदार्थानां प्रत्यक्षप्रमाणेन, केषाञ्चित् अनुमानप्रमाणेन, केषाञ्चित् पदार्थानाम् आप्तागमेन सिद्धिर्भवति इत्यादिकं प्रतिपादितं। तत्र एकः मुख्यः विषयः भवति सांख्यशास्त्रस्य पञ्चविंशतितत्त्वेषु मूलभूता या प्रकृतिः भवति अव्यक्तं प्रधानमित्यपि उच्यते, तस्य सिद्धिः अनुमानप्रमाणेन भवति। कथम् अनुमानप्रमाणेन तस्य सिद्धिर्भवति इति जिज्ञासायां कार्यतस्तदुपलब्धेः इति उक्तम्। अर्थात् महदादि यत् कार्यं भवति तेषां महदादिकार्याणां किञ्चित् कारणमस्ति, यत् कारणमस्ति तदेव प्रधानम् अव्यक्तं मूलप्रकृतिः इति च उच्यते। अत्र कार्यतस्तदुपलब्धेः इत्यनुमाने कश्चन प्रश्नः उदेति। अर्थात् कार्यात् कारणमात्रम् अवगम्यते। अर्थात् महदादि यत् कार्यं भवति तस्य किञ्चित् कारणमस्तु, तच्च कारणं प्रधानम् अव्यक्तमेव इति कथं निर्णेतुं शक्यते इति जिज्ञासायाम् अत्र एतद् अवगन्तव्यं भवति। स्थूलभूतात्मकं यत् कार्यं वर्तते तत् त्रिगुणात्मकमस्ति। कथम् इदं स्थूलभूतात्मकं कार्यं त्रिगुणात्मकमस्ति इति चेत् तत्र उच्यते इदं कार्यं सुखदुःखमोहात्मकमस्ति। सुखदुःखमोहात्मकं कार्यं त्रिगुणात्मकमेव भवति। यतोहि सत्त्वं सुखात्मकं, रजः दुःखात्मकं, तमः मोहात्मकं भवति इति। अतः दृश्यमानं स्थूलम् इदं जगत् त्रिगुणात्मकमस्ति सुखदुःखमोहात्मकत्वेन इति आदौ निर्णीयते। अनन्तरं च त्रिगुणात्मकम् इदं यत् जगत् वर्तते अस्य जगतः यत् कारणं भवति तदपि त्रिगुणात्मकमेव भवति इति रीत्या त्रिगुणात्मिकायाः मूलप्रकृतेः सिद्धिः सांख्यशास्त्रे कर्तव्या। एतत् सर्वं तदानीमेव अस्माभिः साधयितुं शक्यते यदा अस्माभिः कार्यकारणयोः तादात्म्यम् अभ्युपगम्यते इति सांख्यदर्शनस्य प्राद्धान्तः। अत्र सत्कार्यवादे सन्ति विप्रतिपत्तयः। यथा उदाहरणार्थम् असतः सज्जायते इति शून्यवादिनः वदन्ति। एकस्य सतो विवर्तः कार्यजातं न वस्तु सत् इति अद्वैतवेदान्तिनां मतं भवति। सतः असज्जायते इति नैयायिकानां मतं भवति। अर्थात् असतः शून्यात् सज्जायते इति शून्यवादिनां माध्यमिकानां मतं भवति। तेषां मते कार्यकारणयोः तादात्म्यं न सम्भवति। यतोहि कारणं तु निरुपाख्यम् असत् वर्तते, कार्यं सत् वर्तते, सदसदोः तादात्म्यं न सम्भवति इति कृत्वा तेषां मते प्रधानस्य सिद्धिः न सम्भवति। एवमेव एकस्य सतो विवर्तः कार्यजातम्, अर्थात् सतः ब्रह्मणः सर्वमपि कार्यजातं विवर्तः इति वेदान्तिभिः उच्यते। कारणं सत् वर्तते, कार्यं तु सत् नास्ति। अतः तयोः सदात्मकस्य कारणस्य सद्भिन्नस्य कार्यस्य च तादात्म्यं न सम्भवति इति कृत्वा तेषां मतेपि प्रधानस्य सिद्धिः न सम्भवति। अतः सतः असज्जायते एतेषां मते अपि प्रधानस्य सिद्धिर्न सम्भवति नैयायिकानां मतेपि। यतोहि कारणं तु सत् इति उच्यते, कार्यम् असत् इति उच्यते। सदसदोः ऐक्यम् अर्थात् तादात्म्यं न सम्भवति। अर्थात् कारणकार्ययोः कार्यकारणयोः तादात्म्यं यदि न स्वीक्रियते तर्हि प्रधानसिद्धिर्न सम्भवति। तत् कार्यकारणयोः तादात्म्यं प्रतिपादयितुं सत्कार्यवादः अवश्यं स्वीकर्तव्यः इति सांख्याचार्याणां कश्चन आग्रहः राद्धान्तः वर्तते। अतः अत्र विशेषेण नैयायिकानां यत् मतं वर्तते तन्मतखण्डनार्थं सत्कार्यवादम् अत्र साधयन्ति सांख्याचार्याः। तत्र सत्कार्यवादं साधयितुम् इदम् अनुमानं वर्तते प्रसिद्धम्। असदकरणात् उपादानग्रहणात् सर्वसम्भवाभावात् शक्तस्य शक्यकरणात् कारणभावात् च सत्कार्यमिति। अत्र इदम् एकम् अवगन्तव्यं। नैयायिकानां मते कारणं सत्, सांख्यानां मतेपि कारणं सत्, इदं तु समानं। परन्तु
कार्यमपि नैयायिकानां मते सत् भवति उत्पत्त्यनन्तरम्। अतः उत्पत्त्यनन्तरं यत् सत्त्वमस्ति तत् सत्त्वमत्र साध्यं नास्ति। अपि तु साङ्ख्यदर्शनानुसारम् अभिमतम् उत्पत्तेः प्रागपि कार्यस्य सत्त्वं साधनीयम्। अतः अत्र सिद्धसाधनं नास्ति। कार्यं सत्, कार्ये सत्त्वं साधनीयं। तत्र अनुमानपञ्चकं भवति। इदं प्रथमम् अनुमानम् असद् अकरणात्, द्वितीयम् उपादानग्रहणात्, तृतीयं सर्वसम्भवाभावात्, तृतीयं सक्तस्य चतुर्थं सक्तस्य शक्यकरणात्, पञ्चमं कारणभावाच्च इति। अत्र सर्वत्रापि पक्षः साध्यञ्च इति समानमेव वर्तते। कार्यं सत् असदकरणात्, उपादानग्रहणात्, सर्वसम्भवाभावात्, शक्तस्य शक्यकरणात्, कारणभावाच्च इति। अर्थात् यत् कार्यं भवति तत् कार्यम् उत्पत्तेः प्रागपि सत् वर्तते, सत्त्वं भवति, तस्य सत्ता वर्तते, तत्र सत्त्वं साधनीयं। कुतः? असदकरणात्। असदः किमपि करणं न भवति। अर्थात् यद् वस्तु असत् भवति तद् असद् वस्तु केनापि कारणेन सत् कर्तुं न शक्यते। तत्र उदाहरणार्थं वाचस्पतिमिश्रेण उक्तं, न हि शिल्पिसहस्रेणापि नीलं पीतं कर्तुं शक्यते। अर्थात् असत् उत्पत्तेः प्राग् यदि असद् अस्ति चेत् तत्सत् केनापि कर्तुं न शक्यते। अर्थात् असतः स्वोत्पत्तेः प्राग् अविद्यमानस्य अकरणात् उत्पत्त्यभावात् कार्यम् उत्पत्तेः प्रागपि सत् इति अभ्युपगन्तव्यम्। तथैव कार्यं सत् इति प्रतिपादयितुं हेत्वन्तरं वर्तते उपादानग्रहणात्। अस्य एवं व्युत्पत्तिः क्रियते वाचस्पतिमिश्रैः साङ्ख्यतत्त्वकौमुद्याम्। उपादानैः नाम कारणैः, कारणैः सह ग्रहणात् इत्युक्ते कार्यस्य सम्बन्धात्। उपादानकारणैः सह कार्यस्य कश्चन सम्बन्धः भवति। अर्थात् कार्यं कारणसम्बद्धमेव उत्पद्यते इति। असम्बद्धं तु कार्यं कुत्रचिदपि न दृष्टम्। असम्बद्धस्य उत्पत्तिः न सम्भवति। कथम् एतत् वक्तुं शक्यते? तत्र उच्यते, तन्तुसम्बद्धः एव पटः तन्तुभ्यः आविर्भवति, मृत्पिण्डसम्बद्धः एव घटः मृत्पिण्डात् आविर्भवति इति अवश्यं स्वीकर्तव्यं भवति। अन्यथा असम्बद्धाविशेषेण, अर्थात् यदि कारण असम्बद्धमपि कार्यम् उत्पद्यते इति उच्यते, तर्हि यथा पटस्य तन्तुभिः सह कश्चन सम्बन्धः नास्ति, तथैव घटस्यापि तन्तुभिः सह कश्चन सम्बन्धः नास्ति। यदि असम्बद्धस्य उत्पत्तिर्भवति इति उच्यते तस्याम् अवस्थायाम्। अतः असम्बद्धस्य पटस्य तन्तुभ्यः उत्पत्तिः सम्भवति चेत् तद् अविशेषेण असम्बद्धस्य घटस्यापि तन्तुभ्यः उत्पत्तिः स्यात् इति आपत्तिः आगच्छति। तस्मात् एवं वक्तव्यं भवति, सम्बद्धस्यैव अर्थात् कार्यसम्बद्धस्यैव, क्षम्यतां, कारणसम्बद्धस्यैव कार्यस्य उत्पत्तिर्भवति। तर्हि कार्यं कारणसम्बद्धमस्ति पूर्वमेव। यत् असत् कार्यं भवति तत्तु कारणसम्बद्धं भवितुं नार्हति। अतः कार्यम् उत्पत्तेः प्रागपि सत् इति स्वीकर्तव्यमेव। यदि असम्बद्धस्यापि कार्यस्य उत्पत्तिर्भवति इति उच्यताम् एतादृशः प्रश्नः भवति, तत्र उच्यते सर्वसम्भवाभावात्। यदि असम्बद्धस्यापि कार्यस्य उत्पत्ति यदि स्वीक्रियते तर्हि एतादृशी आपत्तिः आगच्छति। एकस्मात् कारणात् सर्वेषामपि कार्याणाम् उत्पत्तिः स्यात्। यतोहि असम्बद्धस्यापि कार्यस्य उत्पत्तिः सम्भवति इति भवद्भिः उच्यते। तर्हि यथा तन्तु असम्बद्धः पट तथैव तन्तु असम्बद्धः घटः, तन्तु असम्बद्धस्य पटस्य उत्पत्तिर् तन्तुभ्यः भवितुं शक्नोति चेत् तन्तु असम्बद्धस्य अन्यस्यापि सर्वस्यापि कार्यस्य उत्पत्ति तन्तुभ्यः भवतु इति प्रश्नः भवति। अत एव उच्यते सर्वसम्भवाभावात्। एकस्मात् कारणात् सर्वेषां कार्याणां सम्भवः उत्पत्तिः न सम्भवति, तस्मात् कार्यम् उत्पत्तेः प्रागपि सत् इति वक्तव्यम्। एवञ्च सम्बद्धम् अर्थात् कार्यसम्बद्धमेव कारणं तत्तत् कार्यं जनयति इति च अभ्युपगन्तव्यम्। तत्र एकः प्रश्नः भवितुमर्हति, कारणे काचन शक्तिः कल्प्यते, स च शक्तिविशेषः तदेव कार्यं जनयति यत् कार्यं जनयितुं समर्थः भवति शक्तिविशेषः। उदाहरणार्थं तन्तुषु कश्चन शक्तिविशेषः वर्तते, स च शक्तिविशेषः पटमेव उत्पादयितुं समर्थः भवति। एवं किञ्चित् चिन्तनं क्रियते चेत् असम्बद्धस्यापि कार्यस्य उत्पत्तिर्भवितुं शक्नोति इति
प्रश्नः भवितुमर्हति, तत्रापि स एव प्रश्नः पुनः आगच्छति, यदि सचशक्तिविशेषः सम्बद्धं कार्यं जनयति उतः असम्बद्धमपि कार्यं जनयति। यदि असम्बद्धमपि कार्यं जनयति इति उच्यते चेत् पूर्ववदेव एकस्मात् कारणात् सर्वस्यापि कार्यस्य उत्पत्तिः आपद्यते। यदि सम्बद्धस्यैव अर्थात् कार्यसम्बद्धमेव कारणं तत्तद् कार्यं जनयति, अथवा सचशक्तिविशेषः सम्बद्धमेव कार्यं जनयति इति उच्यते, तर्हि कार्यं सत् इति स्वीकर्तव्यम् एव। असत् कार्यं कारणसम्बद्धं भवितुं नार्हति इति कृत्वा, अतः शक्तस्य शक्यकरणात् कार्यं सत् इति स्वीकर्तव्यम्। अन्ते भवति कारणभावात्। कारणभावात् इत्युक्ते कारणात्मकत्वात्। कार्यं कारणात्मकं भवति इति तु प्रसिद्धमेव। हेम्नः निर्मितं कुण्डलादिकं सुवर्णमेव, सुवर्णनिर्मितं कुण्डलादिकं सुवर्णमेव, न तु रजतम्। अर्थात् कारणं कार्यात्मकं भवति, कार्यं कारणात्मकं भवति इति तु प्रसिद्धमेव। तर्हि कारणं सत् इति उच्यते नैयायिकैः, कार्यम् असत् इति उच्यते। पुनः कारणं च कार्यात्मकमिति। सत् कारणम् असत् कार्यात्मकं कथं भवितुमर्हति इति कृत्वा, अर्थात् कार्यं कारणात्मकं भवति कारणभावात् इत्युक्ते कारणात्मकत्वात् कार्यस्य। कारणात्मकं भवति कार्यं, कार्यम् असत्, कारणं सत्, तर्हि सत् कारणम् असत् कार्यात्मकं कथं भवितुमर्हति इति कृत्वा, कारणं यथा सत् वर्तते तथैव उत्पत्तेः प्रागपि कार्यमपि सत् इति स्वीकर्तव्यमेव। एवमेव तत्र कार्यकारणयोः अभेदसाधनानि अन्यानि अपि प्रमाणानि तत्र साङ्ख्यतत्त्वकौमुद्यां प्रतिपादितानि वर्तन्ते। तत्र प्रथमम् अनुमानं भवति न पटस्तन्तुभ्यो भिद्यते तन्तुधर्मत्वात्। अत्र अस्मिन् अनुमाने पटः तन्तुभ्यो न भिद्यते, पटे तन्तुभेदाभावः साधनीयः तन्तुधर्मत्वात्। यत्र यत्र तन्तुधर्मत्वं तत्र तत्र तन्तुभेदाभावः वर्तते पटे। इदं तु व्यतिरेक अनुमानं भवति। इह यत् यतो भिद्यते तत्तस्य धर्मो न भवति, यथा गौरश्वस्य धर्मश्च पटस्तन्तूनां तस्मात् नार्थान्तरम्। यत् यतो भिद्यते अर्थात् गौ अश्वात् भिद्यते तस्मात् गौ अश्वस्य धर्मः न भवति। पुनः पटः तन्तुधर्मः वर्तते तस्मात् पटः तन्तुभ्यः न भिद्यते, पटः तन्त्वात्मकः एव वर्तते। एवमेव उपादान उपादेय भावाच्च। यत्र उपादान उपादेय भावः वर्तते तत्र पदार्थयोः परस्परं भेदः न भवति। उदाहरणार्थं तन्तुपटयोः ययोः अर्थान्तरत्वं न तयोः उपादानोपादेय भाव। यथा घटपटयोः उपादानोपादेय भावः नास्ति, तस्मात् अर्थान्तरत्वम् अस्ति। यत्र तु उपादानोपादेय भावः भवति तत्र अर्थान्तरत्वं न सम्भवति। एवमेव इतश्च नार्थान्तरत्वं तन्तुपटयोः संयोगप्राप्त्यभावात्। अर्थात् तन्तुपटयोः पदार्थान्तरत्वं नास्ति, तन्तुः पटः तन्तुभ्यो न भिद्यते, कुतः संयोग अप्राप्त्यभावात्। अर्थान्तरत्वे हि संयोगो दृष्टो। यथा कुण्डवदरयोः यत्र परस्परं पदार्थयोः भेदः भवति तत्र संयोगः भवति अथवा अप्राप्तिः भवति। यदि संयोगः अपि नास्ति अप्राप्तिः अपि नास्ति चेत् तयोः पदार्थयोः परस्परं भेदः न सम्भवति, अतः अभेदः अङ्गीकर्तव्यः। उदाहरणार्थं कुण्डवदरयोः संयोगः वर्तते, तस्मात् कुण्डवदरयोः भेदः वर्तते। हिमवत् विन्ध्ययोः द्वयोः पर्वतयोः अप्राप्तिः वर्तते, तस्मात् तयोः भेदः वर्तते। तन्तुपटयोः संयोगः अपि नास्ति अप्राप्ति अपि नास्ति, अतः संयोग अप्राप्त्यभावात् तन्तुपटयोः नार्थान्तरत्वं, तत्र भेदः नास्ति। एवमेव पटः तन्तुभ्यो न भिद्यते गुरुत्वान्तरकार्य अग्रहणात्। इह यत् यस्मात् भिन्नं तत् तस्मात् तस्य गुरुत्वान्तरं कार्यं गृह्यते। तन्तूनां यद् गुरुत्वं वर्तते तदेव गुरुत्वं पटस्यापि वर्तते, गुरुत्वान्तरकार्य अग्रहणं वर्तते। अतः यत्र यत्र गुरुत्वान्तरकार्य अग्रहणं तत्र तयोः अभेदः सिद्ध्यति, तस्मात् पटः तन्तुभ्यो न भिद्यते गुरुत्वान्तरकार्य अग्रहणात्। अनेनापि अनुमानेन सत्कार्यवादस्य सिद्धिर्भवति। सत्कार्यवाद सिद्धौ सत्याम् एवं वक्तुं शक्यते। सुख दुःख मोहात्मकम् इदं सर्वमपि कार्यं वर्तते। सुखदुःखमोहात्मकत्वेन त्रिगुणात्मकत्वम् अनुमीयते। सर्वमपि कार्यं त्रिगुणात्मकमस्ति इति। अतः अस्य दृश्यमानस्य स्थूलभूतात्मकस्य कार्यस्य यत् कारणं भवति क्रमशः इत्युक्ते स्थूलभूतात्मकस्य कार्यस्य तन्मात्रा लक्षणस्य त्रिगुणात्मकत्वं सिद्ध्यते। पुनः तस्यापि यत् कारणं भवति
अहङ्कारस्वरूपं तस्यापि त्रिगुणात्मकत्वं सिद्ध्यति। पुनः अहङ्कारस्य यत् कारणं भवति बुद्धितत्त्वं तस्यापि त्रिगुणात्मकत्वं सिद्ध्यति। पुनः बुद्धितत्त्वस्य यत् कारणं भवति प्रधानम् अव्यक्तं तस्यापि त्रिगुणात्मकत्वं सिद्ध्यति। अर्थात् मूले आदौ एतद् अवगन्तव्यं कारणयोः तादात्म्यसिद्धौ सत्यामेव कार्येण त्रिगुणात्मकेन कार्येण त्रिगुणात्मकस्य प्रधानस्य सिद्धिः अस्माभिः कर्तुं शक्यते। एतावदेव उक्त्वा विस्तरात् विरमामि। जयतु संस्कृतम्।